नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्वती आदौ प्रमुखाः वार्ताः। ന്യൂസ് ഹെഡ്ലൈൻസ് brought to you by സ്ട്രോബെറി, മാംഗോ, മിക്സ്ഡ് ഫ്രൂട്ട്, പൈനാപ്പിൾ എന്നീ രുചികളിൽ ഹാപ്പി ജാംസ്. उग्रवादीनां लक्ष्यं मुम्बै मात्रकया आतङ्कवादाक्रमणं शृङ्खलां विरचितुम् आसीत्। 4 नगराणि लक्षितानि आसन्। अयोध्या, वाराणसी च लक्ष्यकेन्द्राणि आसन्। पश्चात् ते वीथिम् अवतीर्य सामान्यजनान् गोलिकाप्रहारं कर्तुमपि योजनां विरचितवन्तः। देहली आतङ्कप्रहाराय पाक् तुर्की सम्बन्धः। न्यायबन्धने पतितेभ्यः वैद्येभ्यः पाक् आतङ्कजनैः साकं निकटबन्धः। एतेषां सन्देशप्रेषणम् उकास नाम्नी उपाधिम् उपयुज्य आसीत्। डॉक्टर उमर् नबी नळियाः तुर्कीदेशेन साकं सम्पर्कम् अनवरतं कृतम् इत्यपि आवेदनांशादयः प्राप्तवन्तः। विस्फोटित आत्मघाती उमर् इति वार्तांशस्थिरीकरणं जातमस्ति। स्फोटात् पूर्वं मस्जिद् स्थाने विहारं कृतस्य साक्षिता प्रामाणिकांशाः प्राप्ताः। डॉक्टर शहीन् शाहिदस्य बेस्रा कार्यानमपि प्राप्तमस्ति प्रामाणिकांशरूपेण। शबरीमला शबरीशस्य सुवर्णचोरणप्रकरणे पूर्वदेवस्वं सचिवस्य न्यायबन्धनं भवितुम् अर्हति। मिनिट्स् मध्ये परिष्कारपरिवर्तनं जयश्री एव कृतवती इति वार्तांशस्थिरीकरणम्। ए पद्मकुमाराय अपि समाना परितस्थितिः एव। हृदयविदारितस्थितौ CPM दलीयाः। शबरीगिरौ सुवर्णस्तरं परिशोधितुं SCT विभागः अपि। बिहारस्थ फलनिर्णयः श्वः। फलांश घोषणां कर्तुं जनमाध्यममपि। एक्सिट पोल मूल्याङ्कने समाश्वासे वर्धित आत्मवीर्ये NDA। CPI पक्षं निर्दिष्ट प्रशासनपक्षोपरि हताशां प्राकट्य शिक्षामन्त्री PM श्री आयोजनायां गृहीत निदेशपरिवर्तने अतृप्तिं प्राकटयत्। शिक्षामन्त्री केन्द्र फण्ड् न प्राप्नोति चेत् दायित्वस्वामित्वं शिरोमध्ये न संस्थापयतु इति V शिवन्कुटी अवोचत्। मन्त्रिप्रवर राजनैतिकजागरूकतां पाठयितुम् असमर्थः भवति अहमिति बिनोय् विश्वम् अकथयत्। SIR अभियोगे राज्य सर्वकाराय प्रहारः। SIR विरुद्ध्य समर्पितं याचिकापत्रम् उच्चन्यायालयेन विगणितः। सर्वोच्चन्यायालयं गन्तुं निर्देशः। अधिकाः CPM नेतारः अपि राष्ट्रवादं प्रति तृश्शिवपेरूरे LDF कौन्सिलर् भाजपां संलग्नः समभवत्। पत्तनंतिट्ट जनपदस्थ इडयाडि ब्रांच सेक्रेटरी K हरि तस्य परिवारः च CPM परित्यक्तः अस्ति। वार्ताः विस्तरेण। तद्देशनिर्वाचनस्य दिनाङ्कनिर्णयात् परं राजनैतिकयुद्धं प्रारब्धमस्ति। डिसेम्बर् मासस्य 9-11 दिनाङ्कद्वये स्तरद्वये भविष्यति प्रतियोगिता। वर्धिते वीर्ये सन्ति अधुना NDA, LDF, UDF दलीयाः। मासस्य 9 दिनाङ्के तृशूर्, पालक्काड, मलप्पुरम, कोळिकोड, वयनाड, कण्णूर्, कासरगोड जनपदेषु 11 दिनाङ्के च निर्वाचनं भविष्यति। कण्णूर् जनपदे मट्टन्नूर् नगरसभां विहाय केरले 99,100 तद्देशस्थापनेषु निर्वाचनं भविष्यति। 21 दिनाङ्कपर्यन्तं नामनिर्देशपत्रिकां समर्पयितुं शक्यते। सूक्ष्मपरिशोधना 22 दिनाङ्के भविष्यति। 24 पर्यन्तं यावत् पत्रिकां निष्कासयितुं शक्यते। प्रातः 7 सायं 6 पर्यन्तं निर्वाचनं भविष्यति। सोमवासरतः निर्वाचनकालघट्टं भवति इति केरलीय निर्वाचन कमिश्नर् A शाहजहान् पत्रसम्मेलने अवोचत्। वार्तादलं जनम्।
शबरीमला सुवर्णचोरणप्रकरणे न्यायविचारणा इतः परं कोल्लं विजिलेन्स् न्यायालये भविष्यति इति सूचना। उभयविचारणप्रक्रमे अपि भ्रष्टाचारनिरासक्रममपि आयोजितमस्ति इत्यतः भवति एषा स्थितिः। आतङ्काक्रमणाय तुर्की बन्धं भवति इति सूचना। तुर्कीस्थ राजनगरी अङ्कारास्थाने एव एतदनु षड्यन्त्रविरचनं रचितमासीत्। आतङ्कवादैः तुर्कीदेशेन सह सम्बन्धः कर्तुम् उकाशा इति अपरनामग्रहणं कृतमासीत्। उग्रवादिनः 2020-द्विसहस्रतमवर्षस्य मार्च् मासतः नित्यं तुर्कीदेशं प्रति सम्पर्कं कृतमासीत्। अनेकवारं तत्र पर्यटनमपि कृतमासीत् इत्यस्ति आवेदनसूचना। उकाश इति अरब् शब्दस्य अष्टपादी इत्येव अर्थः। इदं सम्प्रदायम् उपयुज्य भीकराः तुर्कीराष्ट्रेण साकं सम्बन्धम् अकुर्वन्। मुख्यसूत्रधाराः डॉक्टर उमर् उन्नबी बन्धिताः भीकराः मुसमिल् च तुर्कीदेशेन अनुवर्तनेन बन्धम् अकरोत्। भीकरकृत्ये सम्बन्धिताः 20 वर्षस्य मार्च् मासात् तुर्की यात्रां कुर्वन्तः भवन्ति। एते सेशन् आप् उपयुज्य आशयविनिमयम् अकुर्वन्। सेशन् आप् भारते निरीक्षणं कर्तुं न शक्यते। विदेशात् निर्देशं प्राप्तम् इति स्थिरीकरणम् अभवत्। भारतं विरुद्धस्य पाकिस्तानस्य ऑपरेशन् मध्ये तुर्किताः प्राप्ता ड्रोन् यन्त्राणि उपयुक्तानि इति सूचना पूर्वम् एव प्राप्तम् आसीत्। वार्तादलं जनम्। शबरिमला शबरीशस्य सुवर्णचोरणप्रकरणे पूर्वदेवस्वं न्यायबन्धनं भवितुम् अर्हति। मिनिट्स् मध्ये परिष्कारपरिवर्तनं जयश्री एव कृतवती इत्यस्ति वार्तांशस्थिरीकरणम्। ए पद्मकुमाराय अपि समानपरितस्थितिः एव हृदये वितारितः स्थितौ सन्ति CPM दलीयाः। शबरगिरौ सुवर्णस्तरं परिशोधितुम् अधुना वरिष्ठनेतारः अपि समागतः भवति। अस्य भागतया अनुमतिं परिपृष्ट्वा SIT तन्त्रिवर्याय पत्रं प्रैषयत् अस्ति। न्यायविचारणा ए पद्मकुमारं विशेष अन्वेषणसदस्याः इतः परं प्रश्नकरणं करिष्यन्ति। प्रश्नकरणे विलम्बतां प्रदर्शयेत् तर्हि न्यायबन्धनं कर्तुमपि अर्हता भवति। वार्तासंस्कृतम् अत्र सम्पद्यते। अग्रिमवार्तासंस्कृतं श्वः सायं पादोन 5 वादने। अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।